ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणस्पद आनशृण्वन्नोतिभिस्सीदसादनम् ॐ श्रीमहागणाधिपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजनीवती धीनामवित्र्यवतु। श्रीमहासरस्वत्यै नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुस्साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ नमो भगवते रुद्राय। ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यसेम देवहितैयदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। अधात पञ्चाङ्गरुद्राणान्यासपूर्वकं जपहोमार्चनाभिषेकविधिं या आख्यास्यामः। हरिः ॐ। ओङ्कारमन्त्रसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं तस्मै ओङ्काराय नमो नमः। नमस्ते देवदेवेश नमस्ते परमेश्वर नमस्ते वृषभारूढनकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ नमस्ते रुद्रमन्यव उतो तैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुत ते नमः। यात ईशशिवतमा शिवं बभूवते धनुः शिवाचरव्याय तपतया नो रुद्रमुडया। ॐ नमो भगवते रुद्राय। नमो पूर्वाङ्गरुद्राय नमः। महादेवं महात्मानं महापातकनाशनं महापापहरं वन्दे मकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ निधनपतये नमः। निधनपतान्तिकाय नमः। ऊर्ध्वाय नमः। ऊर्ध्वलिङ्गाय नमः। हिरण्याय नमः। हिरण्यलिङ्गाय नमः। सुवर्णाय नमः। सुवर्णलिङ्गाय नमः। दिव्याय नमः। दिव्यलिङ्गाय नमः। भवाय नमः। भवलिङ्गाय नमः। सर्वाय नमः। सर्वलिङ्गाय नमः। शिवाय नमः। शिवलिङ्गाय नमः। ज्वलाय नमः। ज्वललिङ्गाय नमः। आत्माय नमः। आत्मलिङ्गाय नमः। परमाय नमः। परमलिङ्गाय नमः। एतत्सोमस्य सूर्यस्य सर्वलिङ्गगस्तापयति पाणिमन्त्रं पवित्रम्। ॐ नमो भगवते रुद्राय। मम ॐ दक्षिणाङ्गरुद्राय नमः। शिवं शान्तं जगन्नाथं लोकानुग्रहकारणं शिवमेकं परं वन्दे शिकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ सिं अपैतु मृत्युरमृतन्न आगन् वैवस्वतो नो अभयं कृणोतु। परणं वनस्पतेरिवाविनश्यतागुं रयः सचतान्नस्य श्रीपतिः। ॐ नमो भगवते रुद्राय। पश्चिमाङ्गरुद्राय नमः। वाहनं वृषभो यस्य वासुकी कण्ठभूषणं वामे शक्तिधरं वन्दे वकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ वां प्राणानां ग्रन्थिरचिरुद्रोमा विशान्तकः तेनान्नेनाप्यायस्व। नमो रुद्राय विष्णवे मृत्युर्मे पाहि। ॐ नमो भगवते रुद्राय। वां ॐ उत्तराङ्गरुद्राय नमः। यत्र कुत्रस्थितं देवं सर्वव्यापिनमीश्वरं यन्लिङ्गं पूजये नित्यं यकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ यं यो रुद्रो अग्नौ यो अप्सु य ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु। ॐ नमो भगवते रुद्राय। यं ॐ ऊर्ध्वाङ्गरुद्राय नमः। ॐ भूर्भुवस्सुवः ॐ
तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। संवर्ताग्नितटिप्रदीप्तकनकप्रस्पर्धितेजोमयं गम्भीरध्वनिसामवेदजनकं ताम्राधरं सुन्दरम् अद्देन्दुद्दितिलोलपिङ्गलजटाभारप्रबद्धोरगं वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं सूरिणः। ॐ नमो भगवते रुद्राय। ॐ पूर्वमुखाय नमः। ॐ भूर्भुवस्सुवः। ॐ मम अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। कालाभ्रभ्रवराञ्जनद्युतिनिभं व्यावृत्तपिङ्गेक्षणं कर्णोद्भासितभोगिमस्तकमणिप्रोद्गीर्णदंश्राङ्कुरं सर्पप्रोतकपालसुक्तिसकलौ याकीर्णसच्छेखरं वन्दे दक्षिणमीश्वरस्य कुटिलभ्रूभङ्गरौद्रं मुखम्। ॐ नमो भगवते रुद्राय। ॐ दक्षिणमुखाय नमः। ॐ भूर्भुवस्सुवः। ॐ शिं सद्यो जातं प्रपद्यामि सद्ये जाताय वै नमो नमः। सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवे नाति भवे भवस्नुमां भवोद्भवाय नमः। प्रालेयाचलमिन्दुकुन्दधवलं गोक्षीरफेनप्रभं भस्माभ्यक्तमनङ्गदेहदहनज्वालावलीलोचनं ब्रह्मेन्द्रादिमरुद्गणैस्तुतिपदैरभ्यर्चितं योगिभिः वन्देऽहं सकलं कलङ्करहितं स्थाणोर्मुखं पश्चिमम्। ॐ नमो भगवते रुद्राय। ॐ पश्चिममुखाय नमः। ॐ भूर्भुवस्सुवः। ॐ वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकिरणाय नमो बलविकिरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः। गौरं कुङ्कुमपङ्किलं सुतिलकं व्यापाण्डुगण्डस्थलं भ्रूविक्षेपकटाक्षवीक्षणरसः संसक्तकरुणोत्पलं स्निग्धं बिम्बपलाधरं प्रहसितं नीलालकालङ्कृतं वन्दे पूर्णशशाङ्कमण्डलनिभं वक्त्रं हरस्योत्तरम्। ॐ नमो भगवते रुद्राय। ॐ उत्तरमुखाय नमः। ॐ भूर्भुवस्सुवः। ॐ यं ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। व्यक्ताव्यक्तगुणेतरं परतरं षट्त्रिंशतत्त्वात्मकं तस्मादुत्तमतत्त्वमक्षरमिति ध्येयं सदा योगिभिः। ओङ्कारादिसमस्तमन्त्रजनकं सूक्ष्मादिसूक्ष्मं परं शान्तं पञ्चममीश्वरस्य वदनं खव्यापि तेजोमयम्। ॐ नमो भगवते रुद्राय। ॐ ऊर्ध्वमुखाय नमः। पूर्वे पशुपतिः पातु दक्षिणे पातु शङ्करः पश्चिमे पातु विश्वेशो नीलकण्ठस्तदोत्तरे ऐशान्यां पातु मां शर्वाह्याग्नेयां पार्वतीपतिः नैऋत्यां पातु मां रुद्रो वायव्यान्नीललोहितः ऊर्ध्वे त्रिलोचनः पातु अधरायां महेश्वरः एताभ्यो दशदिग्भ्यस्तु सर्वतः पातु शङ्करः नारुद्रो रुद्रमर्चयेतु न्यासपूर्वकं जपहोमार्चनाभिषेकविधिं या आख्यास्यामः। या ते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुवासन्तमया गिरिशन्ताभिशाकसीः शिखायै नमः। अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि तेषां सहस्रयोजने वदन्वानि तन्मसि शिरसे नमः। सहस्राणि सहस्रशो ये रुद्रा अधिभूम्यां तेषां सहस्रयोजने वधन्वानि तन्मसि ललाटाय नमः। अगुंसस्सुषद्वसुरन्तरिक्षसद्धूता वेदिशदतिधिर्धिरो नसतु नृसद्वरसदुतसद्योमसदब्जागोचारुतजा अद्रिजारुतं बृहतु भ्रुवोर्मध्याय नमः। त्र्यम्बकयजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव वन्दनानुत्योर्मुक्षीयमामृतातु नेत्राभ्यां नमः।
नमस्रुत्याय च पत्याय च नमः काट्याय च नीप्याय च नमः सोऽध्याय च सरस्याय च नमो नाध्याय च वैसन्ताय च कर्णाभ्यां नमः मानस्तोकेतनये मान आयुषि मानो गोषु मानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो बधिर्हविष्मन्तो नमसा विधेमते नासिकाभ्यां नमः अवतत्यदनुस्त्वगुं सहस्राक्षशतेषुधे निशीर्यशिल्यानां मुखाशिवो नः सुमना भवा मुखाय नमः नीलग्रीवास्सितिकण्ठाः सर्वा अधः क्षमाचराः तेषागुं सहस्रयोजने वदन्वानि तन्मसि कण्ठाय नमः नीलग्रीवास्सितिकण्ठादिपगुं रुद्रा उपसृताः तेषागुं सहस्रयोजने वदन्वानि तन्मसि उपकण्ठाय नमः नमस्ते अस्त्वायुधाय नातताय दुष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने बाहुभ्यां नमः याते हेतिर्मीडुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा उपबाहुभ्यां नमः परिनो रुद्रस्य हेतिर्वृणक्तु परित्वेषस्य दुर्मतिरघायोः अवस्थिरामगवद्यस्तनुष्वमीड्वस्तोकाय तनयाय मणिबन्धाभ्यां नमः ये तीर्थानि प्रचरन्ति श्रुकावन्तो निषङ्गिनः तेषागुं सहस्रयोजने वधन्वानि तन्मसि अस्ताभ्यां नमः सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनातिभवे भवस्व मां भवोद्भवाय नमः अङ्गुष्ठाभ्यां नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकिरणाय नमो बलविकिरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः तर्जनेभ्यः नमः अघोरेभ्योऽधघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः मध्यमाभ्यां नमः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रप्रचोदयात् अनामिकाभ्यां नमः ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो कनिष्ठिकाभ्यां नमः नमो हिरण्यबाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतयेऽम्बिकापतये उमापतये पशुपतये नमो नमः करतलकरपृष्ठाभ्यां नमः नमो वक्किरिकेभ्यो देवानागुं हृदयेभ्यः हृदयाय नमः नमो गणेभ्यो गणपतिभ्यश्च वो नमः पृष्ठाय नमः नमस्तक्षभ्यो हृदकारेभ्यश्च वो नमः कक्षाभ्यां नमः नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमः पार्श्वाभ्यां नमः विद्युं धनुक्कबद्धिनो विशल्यो बाणवागुम् उत अनीसन्नस्येशव आबूरस्य निसङ्गतिः जठराय नमः हिरण्यगर्भः समवर्तताग्रे भूतस्य जातपतिरेक आसीत् सदाधारपृथिवीं द्यामुते मां कस्मै देवाय हविषा विधेमां नाभ्यै नमः मीडुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृत्यं वसान आचर पिनाकं बिभ्रदागहि कट्यै नमः ये भूतानामधिपतयो विशिखासक्तपद्धिनः तेषागुं सहस्रयोजने वदन्वानि तन्मसि गुह्याय नमः ये अन्नेषु विविध्यन्ति पात्रेषु पिबतो जनानो तेषागुं सहस्रयोजने वदन्वानि तन्मसि अण्डाभ्यां नमः सचिराजातवेदा अक्षरं परमं पदं वेदानागुं शिरवुत्तमं जातवेदसे शिरसि माता ब्रह्मभूर्भुवस्सु वरो अपानाय नमः मानो महान्तमुतमानो अर्भकं मानवुक्षन्तमुतमानवुक्षितं मानो वधेप्यतरं मोतमातरं प्रियामाणस्तनुवो रुद्ररीरिषः ऊर्भ्यां नमः येष ते रुद्रभागस्तञ्जुजस्वतेनावसेन परो मोजवतो ते ह्यवततधन्वा पिनाकहस्तकृत्तिवासाः जानुभ्यां नमः
स्वगुं सृष्टस्य सोमपा बाहुषद्योर्ध्वदन्वा प्रतिहिताभिरस्ता बृहस्पते परिदीयारदेन रक्षोहामित्रागुम् अपबाधमानः जङ्गाभ्या नमः विश्वम्भूतं भुवनं चित्रं बहुधा जातं जायमानं च यतु सर्वो ह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु गुल्पाभ्या नमः एपधां पतिरक्षय ऐलबुधा युयुधः तेषागुं सहस्रयोजने वधन्वानि तन्मसि पादाभ्या नमः अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषको अहीगुश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः कवचाय नमः नमो भिल्मिने च कवचिने च नमः श्रुताय शुश्रुतसेनाय च उपकवचाय नमः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीलुषे अथो ये अससत्वानो हन्तेभ्यो करन्नमः नेत्रत्रयाय पौषटु प्रमुञ्च दन्भनस्त्वमुभयोरात्मयोज्यां याश्च ते हस्तैषवपराता भगवो वप अस्त्राय पटु य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागुं सहस्रयोजने वधन्वानि तन्मसि इति दिग्बन्धः ॐ नमो भगवते रुद्रायेति नमस्कारान्यसेतु ॐ मूर्ध्न्ये नमः नं नासिकायै नमः ॐ ललाटाय नमः भं मुखाय नमः गं कण्ठाय नमः वं हृदयाय नमः तें दक्षिणहस्ताय नमः रुं वामहस्ताय नमः द्रां नाभ्यै नमः यं पादाभ्यां नमः सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः पादाभ्यां नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकिरणाय नमो बलविकिरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः ऊरुभ्यां नमः अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः हृदयाय नमः तत्पुरुषा विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयातु मुखाय नमः ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो मूर्ध्न्यै नमः अस्य श्रीहंसगायत्री स्तोत्रमहामन्त्रस्य आत्मा ऋषिः परमात्मा देवता अव्यक्तगायत्री छन्दः हंसगायत्री प्रसादसिद्ध्यर्थे हंसगायत्री जपे विनियोगः हंसाम् अङ्गुष्ठाभ्या नमः हंसीं तज्जनेभ्या नमः हंसों मध्यमाभ्या नमः हंसैं अनामिकाभ्या नमः हंसौं कनिष्ठिकाभ्या नमः हंसः करतलकरपृष्ठाभ्या नमः हंसां हृदयाय नमः हंसीं शिरसे स्वाहा हंसों शिखायै वषटु हंसैं कवचाय हुं हंसौं नेत्रत्रयाय वौषटु हंसः अस्त्राय पटु ॐ भूर्भुवस्सुवरोमिति दिग्बन्धः गमागमस्तं गमनादिशून्यं चिद्रूपदीपं तिमिरापहारं पश्यामि ते सर्वजनान्तरस्तन्नमामि हंसं परमात्मरूपं देहो देवालयप्रोक्तो जीवो देवः सनातनः त्यजेदज्ञाननिर्माल्यं सोऽहं भावेन पूजयेतु हंस हंसः परमहंसः सोऽहं हंसः सोऽहं हंसः हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयातु हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयातु हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयातु हंस हंसेति यो ब्रूयादहंसो नाम सदाशिवः एवं न्यासविधिं कृत्वा ततः सम्पुटमारभेतु ॐ भूर्भुवस्सुवः ॐ त्रातारमिन्द्रं वितारमिन्द्रगं हवे हवे सुहवगं सोरमिन्द्रम् उवेनुचक्रं पुरोहोतमिन्द्रग्स्वस्ति नो मघवादात्विन्द्रः
ॐ नमो भगवते रुद्राय ॐ पूर्वदिग्भागे इन्द्राय नमः ॐ भूर्भुवस्सुवः ॐ नं त्वन्नो अग्ने वरुणस्य विद्वान् देवस्य हेडो वयासि श्रेष्ठाः यजिष्ठो वह्नितमस्सोऽसु चानो विश्वाद्वेषागुंसि प्रमुग्ध्यस्मत् ॐ नमो भगवते रुद्राय नम ॐ आग्नेयदिग्भागे अग्नये नमः ॐ भूर्भुवस्सुवः ॐ सुगन्नः पन्तामभयं कृणोतु यस्मिन्नक्षत्रे यमयेति राजा यस्मिन्नेनमभ्यषिञ्चन्त देवाः तदस्य चित्रगुं हविषा यजामा ॐ नमो भगवते रुद्राय ॐ दक्षिणदिग्भागे यमाय नमः ॐ भूर्भुवस्सुवः ॐ भं असुन्वन्तमयजमानमिच्छस्तेन स्येत्यान्तस्करस्यान्वेषी अन्यमस्मदिच्छसातयित्या नमो देवि निरृते तुभ्यमस्तु ॐ नमो भगवते रुद्राय भं ॐ निरृतदिग्भागे निरृतये नमः ॐ भूर्भुवस्सुवः ॐ गं तत्त्वायामि ब्रह्मणा वन्दमानस्तदा स आस्ते यजमानो हविर्भिः अहेडमानो वरुणेह बोद्धुरुसगं समान आयुप्रमोषीः ॐ नमो भगवते रुद्राय गं ॐ पश्चिमदिग्भागे वरुणाय नमः ॐ भूर्भुवस्सुवः ॐ वं आनो नियुध्यस्यतिनेभिरध्वरं सहस्रनेभिरुपयाहि यज्ञं वायो अस्मिन् हविषिमादयस्व यूयं पात स्वस्तिभिस्तदा नः ॐ नमो भगवते रुद्राय वं ॐ वायुव्यदिग्भागे वायवे नमः ॐ भूर्भुवस्सुवः ॐ ते वयगुं सोमौ व्रते तव मनस्तनोषु बिभ्रतः प्रजावन्तो असीमहि इन्द्राणी देवी सुभगा सुपत्नी ॐ नमो भगवते रुद्राय तें ॐ उत्तरदिग्भागे कुबेराय नमः ॐ भूर्भुवस्सुवः ॐ रुं तमीश आनञ्जगतस्तस्तु शश्पतिं धियं जन्मवसे होमये वयं पूषाणो यथा वेदसामसगृधे रक्षिता पायुरदब्धस्वस्तये ॐ नमो भगवते रुद्राय ॐ ईशान्यदिग्भागे ईशानाय नमः ॐ भूर्भुवस्सुवः ॐ द्राम् अस्मे रुद्रामेहना पर्वतासो वृत्रहत्ये परहूतौ सजोषाः यः शंसते स्तुपते धायि वज्र इन्द्रज्येष्ठा अस्माम् अवन्तु देवाः ॐ नमो भगवते रुद्राय द्राम् ॐ ऊर्ध्वदिग्भागे आकाशाय नमः ॐ भूर्भुवस्सुवः ॐ यं स्योना पृथिविभवा वृक्षरा निवेशनीं यच्चानः शर्मसप्रदाः ॐ नमो भगवते रुद्राय यं ॐ अधोदिग्भागे पृथिव्यै नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च त्रातारमिन्द्रमवितारमिन्द्रगं हवे हवे सुहवगुं सोरमिन्द्रं वेणुचक्रं पुरोहोतमिन्द्रगुस्वस्ति नो भगवाधात्विन्द्रः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय ॐ पूर्वदिग्भागे ललाटस्थाने इन्द्राय नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च त्वन्नो अग्ने वरुणस्य विद्वान् देवस्य हेडो वयासि श्रेष्ठाः यजिष्ठो वह्नितमस्सोऽसु चानो विश्वाद्वेषागुंसि प्रमुग्ध्यस्मत् नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय ॐ आग्नेयदिग्भागे नेत्रस्थाने अग्नये नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च सुगन्धः पन्तामभयं कृणोतु यस्मिन्नक्षत्रे यमयेति राजा यस्मिन्नेनमभ्यषिञ्चन्त देवाः
तदस्य चित्रगुं हविषाय जामां नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय ॐ दक्षिणदिग्भागे कर्णस्थाने यमाय नमः ॐ भूर्भुवस्सुवः ॐ भं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च असुन्वन्तमयजमानमिच्छस्तेन स्येत्यान्तस्करस्यान्वेषी अन्यमस्मदिच्च सातयित्या नमो देवि निवृते तुभ्यमस्तु नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय भं ॐ निर्दिग्भागे मुखस्थाने निवृतये नमः ॐ भूर्भुवस्सुवः ॐ गं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च तत्त्वायामि ब्रह्मणा वन्दमानस्तदा स आस्ते यजमानो हविर्भिः अहेडमानो वरुणे हवो दृशुगुं समान आयुप्रमोषीः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय गं ॐ पश्चिमदिग्भागे बाहुस्थाने वरुणाय नमः ॐ भूर्भुवस्सुवः ॐ वं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च आनो नियुद्भिस्यतनेभिरध्वरं सहस्रनेभिरुपयाहि यज्ञं वायो अस्मिन् हविषि मादयस्व योऽयं पात स्वस्तिभिः सदा नः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय वं ॐ वायुवदिग्भागे नासिकास्थाने वायवे नमः ॐ भूर्भुवस्सुवः ॐ ते नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च वयगुं सोमौ व्रते तव मनस्तनोषु बिभ्रतः प्रजावन्तो असीमहि इन्द्राणी देवी सुभगा सुपत्नी नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय तें ॐ उत्तरदिग्भागे जठरस्थाने कुबेराय नमः ॐ भूर्भुवस्सुवः ॐ ऋं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च तमीश आनञ्जगतस्तस्तु षष्पतिं धियं जन्ममवसे होमये वयं पोषाणो यथा वेदसामसद्रुधे रक्षिता पौरलब्धस्वस्तये नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय ॐ ईशान्यदिग्भागे नाभिस्थाने ईशानाय नमः ॐ भूर्भुवस्सुवः ॐ द्रां नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च अस्मे रुद्रामेहना पर्वतासो वृत्रहत्ये बरहूतौ सजोषाः यस्यंसते स्तुवते धायि वज्र इन्द्रज्येष्ठा अस्माम् अवन्तु देवाः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय द्रां ॐ ऊर्ध्वदिग्भागे मूर्धस्थाने आकाशाय नमः ॐ भूर्भुवस्सुवः ॐ यं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च स्योना पृथिवी भवानृक्षराणि वेशनीं यच्चानशर्मसप्रदाः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय यं ॐ अधोदिग्भागे पारस्थाने पृथिव्यै नमः ॐ भूर्भुवस्सुवः ॐ
विभूरसि प्रवाहनो रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मामाहि गुंसीः ॐ नमो भगवते रुद्राय ॐ शिखास्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ आं वह्निरसि हव्यवाहनो रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मामाहि गुंसीः ॐ नमो भगवते रुद्राय ॐ शिरसि स्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ इं स्वात्रोषि प्रचेता रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मामाहि गुंसीः ॐ नमो भगवते रुद्राय ॐ मूर्ध्निस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ईं तुदोषि विश्ववेदा रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मामाहि गुंसीः ॐ नमो भगवते रुद्राय ॐ ललाटस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ उसिगसि कवि रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मामाहि गुंसीः ॐ नमो भगवते रुद्राय ॐ नेत्रस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ अङ्गारिरसि बम्बारी रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मामाहि गुंसीः ॐ नमो भगवते रुद्राय ॐ कर्णस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ रुम् अवस्युरसितुवस्वा रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मामाहि गुंसीः ॐ नमो भगवते रुद्राय ॐ मुखस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ रूं चन्द्यूरसि मार्जालीयो रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मामाहि गुंसीः ॐ नमो भगवते रुद्राय ॐ कण्ठस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ नृं सम्राडशिक्षाणो रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मामाहि गुंसीः ॐ नमो भगवते रुद्राय ॐ बाहुस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ नृं परिसध्योचि पवमानो रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मामाहि गुंसीः ॐ नमो भगवते रुद्राय ॐ हृदयस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ यें प्रतक्वासि नमस्वा रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मामाहि गुंसीः ॐ नमो भगवते रुद्राय ॐ चिनाभिस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ऐं असमृष्टोऽसि हव्यसूदो रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मामाहि गुंसीः ॐ नमो भगवते रुद्राय ॐ कटिस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ऋतधामासि सुवज्ज्योति रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मामाहि गुंसीः ॐ नमो भगवते रुद्राय ॐ ऊरुस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ब्रह्मज्योतिरसि सुवद्धामा रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मामाहि गुंसीः ॐ नमो भगवते रुद्राय ॐ जानुस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ अजोऽस्येकपात् रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मामाहि गुंसीः ॐ नमो भगवते रुद्राय ॐ जङ्गास्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ अहिरसि बुध्नयो रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मामाहि गुंसीः ॐ नमो भगवते रुद्राय ॐ पादस्थाने रुद्राय नमः त्वकस्तिगतैः सर्वपापैः प्रमुच्यते सर्वभूतेष्वपराजितो भवति ततो भूतप्रेतपिशाचबद्धब्रह्मराक्षसयक्षयमदूतशाकिनी डाकिनी अग्निसर्पस्वापदशत्रुतस्करज्वराद्युपद्रवजोपघाताः सर्वे ज्वलन्तं पश्यन्तु मां रक्षन्तु यजमानं रक्षन्तु सहकुटुम्बानां रक्षन्तु सर्वान् महाजनान् रक्षन्तु
मनो ज्योतिर्जुषदामाज्यं विच्छिन्नै यज्ञगुं समिमं ददातु या यष्टा वशसो निमुचश्च ताः सन्दधामि हविषा घृतेनां गुह्याय नमः अबो ओद्यग्निः समिधा जनानां प्रतिधेनुमिवायतीमुषासं यः वा इव प्रभयामुज्जिहाना प्रभानवस्य नाकमच्च नाभ्यै नमः अग्निर्मूर्धा दिवः ककुत्पतिपृथिव्या अयम् अपागुं रेतागुं सजिन्वती हृदयाय नमः मूर्धानं दिवो अरतिं पृथिव्या वै ईश्वानरमृताय जातमग्निं कविगुं सम्राजमदितिं जनानामासन्नापात्रं जनयन्त देवाः कण्ठाय नमः मर्माणि ते वर्मभिश्चादयामि सोमस्त्वा राजावृतेनाभिवस्तां पुरोर्वर्यो वरिवस्ते अस्तु जयन्तं त्वामनुमदन्तु देवाः मुखाय नमः जातवेदा यदि वा पावकोऽसि वैश्वानरो यदि वा वैद्युतोऽसि सम्प्रजाभ्यो यजमानाय लोकम् ऊर्जं पुष्टिं ददद्याववृत्स्वा शिरसे नमः ब्रह्मा आत्मन् वदसृजतां तदकामयतां समात्मना पद्येति आत्मन्नात्मन्युत्यामन्त्रयतां तस्मै दशमघुं हूतप्रत्यशृणोतु सदशहूतो भवतु दशहूतो ह वै नामैषः तं वा एतं दशहूतगुं सन्तं दशहूतेत्याशिक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन्यित्यामन्त्रयतां तस्मै सप्तमगुं हूतप्रत्यशृणोतु स सप्तहूतो भवतु सप्तहूतो ह वै नामैषः तं वा एतगुं सप्तहूतगुं सन्तं सप्तहूतेत्याशिक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन्यित्यामन्त्रयतां तस्मै षष्ठगुं हूतप्रत्यशृणोतु स षड्ढूतो भवतु षड्ढूतो ह वै नामैषः तं वा एतगुं षड्ढूतगुं सन्तं षड्ढूतेत्याशिक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन्यित्यामन्त्रयतां तस्मै पञ्चमगुं हूतप्रत्यशृणोतु स पञ्चहूतो भवतु पञ्चहूतो ह वै नामैषः तं वा एतं पञ्चहूतगुं सन्तं पञ्चहूतेत्याशिक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन्यित्यामन्त्रयतां तस्मै चतुर्दगुं हूतप्रत्यशृणोतु स चतुर्हूतो भवतु चतुर्हूतो ह वै नामैषः तं वा एतं चतुर्हूतगुं सन्तं चतुर्हूतेत्याशिक्षते परोक्षेण परोक्षप्रियाय वहि देवाः तमब्रवीतु त्वं वै मे नेदिष्टगुं हूतप्रत्यस्रौषीः त्वयैनानाख्यातार इति तस्मानु हैनागश्चतुर्हूतार इत्याशिक्षते तस्मा शुश्रूषपुत्रा नागुं हृद्यतमः नेदिष्टो हृद्यतमः नेदिष्टो ब्रह्मणो भवति य एवं वेद आत्मने नमः येनेदं भूतं भुवनं भविष्यत् परिगृहीतममृतेन सर्वं येन यज्ञस्त्रायते सप्तहूता तन्मे मनस्शिवसङ्कल्पमस्तु येन कर्माणि प्रचरन्ति धीरा यतो वाचा मनसा चारुयन्ति यः संहितमनुसयन्ति प्राणस्तन्मे मनस्शिवसङ्कल्पमस्तु येन कर्माण्यपशो मनीषिणो यज्ञे कृण्वन्ति विदधेषु धीराः यदपूर्वै यक्षमन्तप्रजानां तन्मे मनस्शिवसङ्कल्पमस्तु यत्र ज्ञानमुत चेतो ददश्च यज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नरुते किञ्चन कर्म क्रियते तन्मे मनस्शिवसङ्कल्पमस्तु सुषारदिरस्वानि वयन्मनुष्यान्ने नीयतेभिषुभिर्वाजिन इव हृत्प्रतिष्ठन्त्यतचिरञ्जीविष्टं तन्मे मनस्शिवसङ्कल्पमस्तु यस्मिन् रुचः सामययोगं स यस्मिन् प्रतिष्ठारतनाभाविवाराः यस्मिग्गश्चित्तगुं सर्वमोतं प्रजानां तन्मे मनस्शिवसङ्कल्पमस्तु
यदत्वषष्टं च शतगुं सुवीरैर्यज्ञस्य गुह्यन्नवनाभमाय्यं दश पञ्चत्रिगुंशतैर्यत्परं च तन्मे मनःशिवसङ्कल्पमस्तु यज्जाग्रतो दूरमुदैति दैवं तदु सुप्तस्य तदैवैति दूरङ्गमं ज्योतिषां ज्योतिरेकं तन्मे मनःशिवसङ्कल्पमस्तु येनेदं विश्वं जगतो बभूव ये देवापि महतो जातवेदाः तदेवाग्निस्तमसो ज्योतिरेकं तन्मे मनःशिवसङ्कल्पमस्तु येन द्यौ पृथिवी चान्तरिक्षं च ये पर्वताः प्रदिशो दिशश्च येनेदं जगद्व्याप्तं प्रजानां तन्मे मनःशिवसङ्कल्पमस्तु ये मनोहृदये च देवा ये दिव्या आपो ये सूर्यरश्मिः ते श्रोत्रे चक्षुषी सञ्चरन्तं तन्मे मनःशिवसङ्कल्पमस्तु अचिन्त्यं च प्रमेयं च व्यक्ताव्यक्तपरं च यत् सूक्ष्मतरं ज्ञेयं तन्मे मनःशिवसङ्कल्पमस्तु एकाशदशशतं च सहस्रं चायुतं च नुयुतं च प्रयुतं चाद्भुतं च यद्भुतं च तन्मे मनःशिवसङ्कल्पमस्तु ये पञ्चदशशतगुं सहस्रमयुतं यद्भुतं च ते अग्निचित्तेष्टकाष्टगुं शरीरं तन्मे मनःशिवसङ्कल्पमस्तु वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् यस्य योनिं परिपश्यन्ति धीरास्तन्मे मनःशिवसङ्कल्पमस्तु यस्त्यैतं धीरा पुनन्ति कवयो ब्रह्माणमेतं त्वा वृणुतुमिन्दं स्थावरं जङ्गमं द्यौराकाशं तन्मे मनःशिवसङ्कल्पमस्तु परात् परतरं चैव यत्पराश्चैव यत्परं यत्परात् परतो ज्ञेयं तन्मे मनःशिवसङ्कल्पमस्तु परात् परतरो ब्रह्म तत्परात् परतो हरिः तत्परात् परतो दीशस्तन्मे मनःशिवसङ्कल्पमस्तु या वेदादिषु गायत्री सर्वव्यापी महेश्वरी ऋग्यः सामादर्वैश्च तन्मे मनःशिवसङ्कल्पमस्तु यो वै देवं महादेवं प्रयतः प्रणवः शुचिः यः सर्वे सर्ववेदैश्च तन्मे मनःशिवसङ्कल्पमस्तु प्रयतः प्रणवोङ्कारं प्रणवं पुरुषोत्तमम् ओङ्कारं प्रणवात्मानं तन्मे मनःशिवसङ्कल्पमस्तु योऽसौ सर्वेषु वेदेषु पठ्यते ह्यज ईश्वरः अकायो निर्गुणो ह्यात्मा तन्मे मनःशिवसङ्कल्पमस्तु गोभिर्जुष्टं धनेन ह्यायुषा च बलेन च प्रजया पशुभिः पुष्कराक्षं तन्मे मनःशिवसङ्कल्पमस्तु त्र्यम्बकयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतात् तन्मे मनःशिवसङ्कल्पमस्तु कैलासशिखरे रम्ये शङ्करस्य शिवालये देवतास्तत्र मोदन्ते तन्मे मनःशिवसङ्कल्पमस्तु कैलासशिखरावासं हिमवद्गिरिकन्यकां नीलकण्ठं त्रिनेत्रं च तन्मे मनःशिवसङ्कल्पमस्तु विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो हस्तवत विस्परस्पातु सम्बाहुभ्यान्नमतिसम्पतत्रयद्या वा पृथिवी जनयन् देव एकस्तन्मे मनःशिवसङ्कल्पमस्तु चतुरो वेदानधीत सर्वशास्त्रमयं विदुः इतिहासपुराणान् तन्मे मनःशिवसङ्कल्पमस्तु बाणस्तोकेतनये मान आयुषिमानो गोषुमानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वधीर्हविष्मन्तो नमसा विधेमते तन्मे मनःशिवसङ्कल्पमस्तु मानो महान्तमुतमानो अर्धकं मानवुक्षन्तमुतमानवुक्षितम् मानो वधे पितरं मोतमातरं प्रियामाणस्तनुवो रुद्ररिषस्तन्मे मनःशिवसङ्कल्पमस्तु ऋतगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमस्तन्मे मनःशिवसङ्कल्पमस्तु कद्रुद्धाय प्रचेतसे मीढुष्टमाय तव्यसे वोचेमचन्तमगुं हृदे सर्वो ह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु तन्मे मनःशिवसङ्कल्पमस्तु ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विसीमतः सुरुषो वेन आवह स बुद्ध्या उपमा अस्य विष्ठा सतश्च योनिमसतश्च विवस्तन्मे मनःशिवसङ्कल्पमस्तु
यः प्राणतो निमिषतो महित्वैकयद्राजा जगतो बभूव य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेम तन्मे मनस्शिवसङ्कल्पमस्तु या आत्मदा बलदा यस्य विश्व उपासते प्रचितै यस्य देवाः यस्य छायामृतै यस्य मृत्युः कस्मै देवाय हविषा विधेम तन्मे मनस्शिवसङ्कल्पमस्तु यो रुद्रो अग्नौ यो अप्सु य ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तन्मे मनस्शिवसङ्कल्पमस्तु गन्धद्वारान्तुरादर्शा नित्यपुष्टाङ्करीषिणीं ईश्वरीगुं सर्वभूतानां तामियोपह्वये श्रियं तन्मे मनस्शिवसङ्कल्पमस्तु नमकञ्चमकञ्चैव पुरुषोक्तञ्च यद्विदुः महादेवं च तत्तुल्यं तन्मे मनस्शिवसङ्कल्पमस्तु युदगुं शिवसङ्कल्पगुं सदा ध्यायन्ति ब्राह्मणाः ते परं मोक्षं गमिष्यन्ति तन्मे मनस्शिवसङ्कल्पमस्तु ॐ नमो भगवते रुद्राय शिवसङ्कल्पगुं हृदयाय नमः सहस्रशीरुषा पुरुषः सहस्राक्षः सहस्रपादं स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतै यच्च भव्यम् उतामृतत्तस्येषाणः यदन्नेनातिरोहति एतावानस्य महिमाम् अतो जायागुश्च पूरुषः पादोश्च विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वपदैत्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वङ्घ्यक्रामतो शासनानशने अभि तस्माद्विराडजायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चाद्भूमिमधो पुरः यत्पुरुषेण हविषा देवायज्ञमतन्वता वसन्तो अस्यासीदाज्यं ग्रीष्मयध्वः सप्तास्यासन् परिधयः त्रिसप्तसमिधः कृताः देवायज्ञं तन्वानाः अबध्नन् पुरुषं पशुं तैयज्ञं वरेषि प्रोक्षन्नो पुरुषं जातमग्रतः तेन देवा अयजन्तां साध्या ऋषयश्च ये तस्मादिज्ञाः सर्वहुतः संवृतं वृषदाज्यं पशुगुस्तागुश्चक्रे वायव्यानो आरण्यान् ग्राम्याश्च ये तस्मादिज्ञाः सर्वहुतः ऋषः सामान्यजज्ञिरे छन्दागुं च जज्ञिरे तस्मात् यजुस्तस्मादजायत तस्मादस्वा अजायन्ताम् एके चोभयादतः गावो हजज्ञिरे तस्माज्जाता अजावयः यत्पुरुषं व्यददुः कथिता व्यकल्पयन् मुखं खिमस्य कौ बाहु कावूरूपाधावुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरू तदस्य द्वैस्यः पद्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षो सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोऽध्यौ समवर्तत पद्भ्यां भूमिर्दिशस्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यदास्ते धाता पुरस्ताद्यमुदा जहार चक्रप्रविद्वान् प्रदिशस्ततस्रः तमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् तेह नाकं महिमानः सचन्ते यत्र पूर्वे साध्या सन्ति देवाः ॐ नमो भगवते रुद्राय पुरुषसूक्तगुं शिरसे स्वाहा अद्य सम्भूतपृथिव्यैरसाच्च विश्वकर्मणः संवर्तताधिं तस्य त्वष्ठा विदधद्रूपमेति तत्पुरुषस्य विश्वमायाणमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात्
तमेवं यद्वानमृतैः भवति नान्यः पन्था विद्यते यनायां प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे रेश्चते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अस्मिन्व्यात्तम् इष्टं मनिषाणाम् अमुं मनिषाणां सर्वं मनिषाणाम् ॐ नमो भगवते रुद्राय उत्तरनारायणगुंसिखायै वषट् आशुस्सिषाणो वृषभो न युग्मो घना घनः क्षोभनर्सर्षणीनाम् संक्रन्दनो निमिषयेकवीरस्य तगुंसेन अजयः साकमिन्द्रः संक्रन्दनेन निमिषेन जिष्णुना युत्कारेण दुश्च्यवनेन दुष्णुना तदिन्द्रेण जयतसः सहद्वै युधो नरहिषुहस्तेन वृष्णा सैषुहस्तैः सरिसङ्गिभिर्वसै सृग्स्रष्टा सयुध इन्द्रो गणेन सगुं सृष्टसि सोमपा बाहुषद्यो ऊर्ध्वधन्वा प्रतिहिताभिरस्ता बृहस्पते परिधीया रथेन रक्षोहा मित्रागुम् अपबाधमानः प्रपञ्चन् सेना आप्रवृणो युधाजयन्नस्माकमेध्यवितारधानाम् गोत्रभिदं गोविदं वज्रबाहुं जयन्तमज्ञप्रमुनन्तमोजसाम् यमगुं स जाता अनुवीरयद्वमिन्द्रगुं सकायोऽनुसगुं रवध्वं बलविज्ञायस्तविरप्रवीरः सहस्वान् वाजी सहमानवग्रह अभिवीरो अभिसत्त्वा सहोजा जयेत्रमिन्द्रदमातिष्ठगोवितो अभिगोत्राणि सहसा गाहमानो दायो वीरस्य तमन्युरिन्द्रः दुश्चवनपृतनाषाढयुध्योऽस्माकगुं सेना अवतु प्रयुस्सु इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा यज्ञपुर एतु सोमः देवसेनानां विभञ्जतीनां जयन्तीनां मरुतो यन्त्वग्रे इन्द्रस्य वृष्णो वरुणस्य राज्ञ आदित्यानामरुतागुं सद्दवग्रं महामनसा भुवनच्चवानां घोषो देवानां जयतामुदस्तात् अस्माकमिन्दः समृतेषु ध्वजे स्वस्माकय्या इषवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्तु अस्मानुदेवा अवताहवेषु उद्दर्शयमगवन्नायुधान्युः सत्त्वनां मामकानां महागुंसि उद्धृत्रहन् वाजिनान्युद्रधानां जयतामेतु घोषः उपप्रेतजयता नरस्थिरा वस्सन्तु बाहवः इन्द्रो वस्यर्म यच्चत्कना दृश्या यदा सदा अवसृष्टा परापतशरव्ये ब्रह्मसगुंसिता गच्छामित्रान् प्रविशमैषान् कञ्चनोच्छिषः मर्माणि ते वर्मभिश्चादयामि सोमस्त्वा राजामृतेनाभिवस्ताम् उरोर्वरीयो वरिवस्ते अस्तु जयन्तं त्वामनुमदन्तु देवाः यत्र बाणा सम्पतन्ति कुमारा विशिका इव इन्द्रो नस्तत्र वृत्रः विश्वः शर्म यच्छतु असुरा न जयन्तदप्रतिरदस्या प्रतिरदत्तं यदप्रतिरदं द्वितीयो होतान्वाह प्रत्येव तेन यजमानो भ्रातुव्याञ्जयत्यदो अनभिजितमेवाभिजयति दशच्चं भवति दशा अक्षरा विराजेमौ लोकौ विधृतावनयोर्लोकयोर्विधृत्या अधो दशा अक्षरा विराडन्नं विराज्येवान्नाद्ये प्रतितिष्ठत्यस दिववाम् अन्तरिक्षमन्तरिक्षमिवाग्निध्रमाग्निध्रे ॐ नमो भगवते रुद्राय आशुस्सुषाणो अप्रतिरथं कवचायहम् प्रतिपूरुषमेककपाला निर्वपत्येकमतिरिक्तय्यावन्तो गृह्या आस्मस्तेभ्यः कमकरं पशूनागुं शर्मासि शर्म यजमानस्य शर्म मे यच्चैक एव रुद्रो न द्वितीयाय तस्थ आकुस्ते रुद्रपशुस्तञ्जुषस्त्वैषते रुद्रभागः सहस्रस्राम्भिकया तञ्जुजस्व भेषजङ्गभेश्वाय पुरुषाय भेषजमधो
अस्मभ्यं भेषजगुं सुभेषजै यदा सती सुतं मेषायमेष्या अव आम्बरुद्रमदिमह्यपदेवन्त्रयम्बकं यदा न श्रेयसकरद्यदानो वश्यसकरद्यदानः पशुमतकरद्यदानो व्यवसाययातु त्र्यम्बकैर्यामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनानुत्योर्मुक्षीयमामृतातु एष ते रुद्रभागस्तञ्जुजस्वतेनावसेन परो मूजवतो ते ह्यवतदन्वापिनाकहस्तकृत्तिवासाः प्रतिपूरुषमेककपालान् निर्वपतिं जाता एव प्रजा रुद्रान् निर्वदयते एकमतिरिक्तं जनिष्यमाना एव प्रजा रुद्रान् निर्वदयते एककपाला भवन्ति एकधैव रुद्रं निर्वदयते नाभिघारयति यदभिघारयेतु अन्तरवचारुणगं रुद्रं कुर्यात् एकोन्मुखेन यन्ति तद्धि रुद्रस्य भागधेयम् इमान् दिशयन्ति एषा वै रुद्रस्य दिक् स्वायामेव दिशि रुद्रं निर्वदयते रुद्रो वा अपसुकाया आहुत्यै नातिष्ठताम् असौ ते पशुरिति निर्दिशेद्यन्दिश्यात् यमेव द्वेष्टि तमस्मै पशुन्निर्दिशति यदि न द्विष्यात् आकुष्टे पशुरिति ब्रूयात् न ग्राम्यान् पशून् हिनस्ति नारण्यानु चतुष्पदे जुहूति एष वा अग्निना षड्विशो नाम अग्निवत्येव जुहूति मध्यमेन पर्णेन जुहूति सृग्वेषाम् अधो खलु अन्तमेनैव होतव्यम् अन्तत एव रुद्रं निर्वदयते एष ते रुद्रभागः सहस्राम्बिकयात्याः एष ते रुद्रभागः सहस्रस्राम्बिकयेत्याः चरद्वा अस्याम्बिका स्वसां तया वा एष हिनस्तिं यगुं हिनस्तिं तयैवैनगुं सहसमयति भेषजङ्गवयित्याः यावन्त एव ग्राम्याः पशवः तेभ्यो भेषजं करोति अव आम्बरुद्रमदिमहीत्याः आशिषमेवैतामासास्ते त्र्यम्बकैजामहयित्याः मृत्योर्मुक्षीयमामृतादिति वा वै तदाह उत्किरन्ते भगस्य लीप्सन्ते मूते कृत्वा सचन्ति यदा जनय्यते वसङ्करोति तादृगे वदतु एष ते रुद्रभाग इत्याह निरवत्यै अप्रतीक्षमायन्ति अपः परिषिञ्चति रुद्रस्यान्तरहित्यै प्रवायेते एस्मान् लोकाच्यवन्ते ये त्र्यम्बकैश्चरन्ति आदित्यञ्चरुं पुनरेत्य निर्वपति यं वा अदितिः अस्यामेव प्रतितिष्ठन्ति ओ नमो भगवते रुद्राय प्रतिपूरुषं बिभ्राडिति नेत्रत्रयाय वौषटु त्वमग्ने रुद्रो असुरो महो दिवस्त्वगुं सिद्धो मारुतं पृक्षयीशिषे त्वं वातैररुणैर्यासि शङ्कयस्त्वं पूषा विदतः पाशिनुत्मनाम् आवो राजानमद्वरस्य रुद्रगुं होतारगुं सत्ययजगुं रोदस्योः अग्निं पुरातनयत्नो रचित्ताद्धिरन्यरूपमवसे कृणुध्वम् अग्निर्होता निससादाय जीयानुपस्ते मातुः सुरभावुलोके युवा कविपुरनिष्ठरुता वा दत्ता कृष्णीनामुतमध्ययुद्धः साध्वीमकद्देववीतिन्नो अद्य यज्ञस्य जिह्वामविदामगुह्यां स आयुराघा सुरभिर्वसानो भद्रामकर्देवहूतिन्नो अध्याम् अक्रन्ददग्निस्तनयन्निवद्योः क्षामारेरिहद्वीरुदः समञ्जन्नं सद्यो जज्ञानो विहिमिद्दो अत्यदा रोदसी भारुणा भात्यन्तः तिवे वसूनि पूर्वणीकहोतर्दोषावस्तोरेरिरे यज्ञियासः क्षामेव विश्वा भुवनानि यस्मिन् सगुं सौभगानि तदिरे पावके तुभ्यन्ता अङ्गिरस्तमविश्वा सुक्षितय पृथको अग्ने कामाय ये मिरे अस्यामतं काममग्ने तवोत्यस्यामरयुगुं रयुवः सुवीरम् अस्यामवाजमविवाजयन्तोऽस्यामद्युम्नमजराजरन्ते श्रेष्ठय्यविष्ठभारताग्ने द्युमन्तमाभरां
वसो पुरुस्पृहगुं रयिं सस्वितानस्तन्यतो रोचनस्ता अजरेभिर्नानदद्दिर्यविष्टः यः पावकः पुरुतमः पुरोनिपृतो नियग्निरनुयाति बर्वन्नो आयुष्टे विश्वतो धददयमग्निर्वरेण्यः पुनस्ते प्राण आयति परायक्ष्मगुं सुभामिते आयुर्द अग्ने हविषो जुषाणो घृतप्रतीको घृतयो निरेधिं घृतं पीत्वा मधुचारुगव्यं पितेव पुत्रमभिरक्षितादिमं तस्मै ते प्रतिहर्यते जातवेदो विचर्षणे अग्ने जनामि सुष्ठितिं देवस्परिप्रथमं जज्ञे अग्निरस्मद्वितीयं परिजातवेदाहं तृतीयमप्सुनृमणा अजस्रमिन्दाणयेनञ्जरते स्वाधीः शुचिपावकवन्द्योऽग्ने बृहद्भिरोचसे त्वङ्घृतेभिराहुतः दृशानो रुक्मवर्यावद्यौ दुर्दर्शमायुश्रिये रुचाणः अग्निरमृतो अभवद्वयोभिर्यदेनन्द्यौरजनयः सुरेताः आयदिशे नृपतिन्तेज आनुःशुचिरेतो निषक्त्यन्द्यौरभीके अग्निशब्दमणवद्ययुवानग्स्वादयञ्जनयः सोदयच्च स तेजीयसा मनसा त्वोत उत शिक्षस्वपत्यस्य शिक्षोः अग्नेरायोर्नृतमस्य प्रभूतौ भूयामसे सुष्ठुतयश्च वस्वः अग्ने सहन्तमामरद्युम्नस्य प्रासहारयिं विश्वायच्छर्षणीरभ्यासा वाजेषु सा सहतु तमग्ने पृतना सहगुं रयिगुं सहस्व आभरां त्वगुं हि सत्यो अद्भुतो दाता वाजस्य गोमतः वक्षान्नाय वशान्नाय सोमपृष्ठाय वेदसे सोमैर्विधेयमाग्नये वद्माहि सोनो अस्यद्मसद्वा चक्रे अग्निर्जन्षाज्यमान्नम् सत्त्वन्नवोर्जसनवोर्जन्धाराजेवजेरवृक्षेक्षेष्यन्तः अग्न आयोगुंसि पवस आशुवोर्जमि सञ्चनः आरेभादस्वदुच्छुणाम् अग्ने पवस्वस्वप अस्मे वक्षस्सु वीर्यं ददत्पोषगुं रयिं मयीम् अग्ने पावकरोचिषा मन्द्रया देवजिह्वया आदेवान् वक्षि यक्षिषां सनः पावकधीरिवोऽग्ने देवागुं इहावहाम् उपयज्ञगुं हविश्चनः अग्निः शुचिव्रतमः शुचिर्विप्रः शुचिकविः शुचिरोचत आहुतः उदग्ने शुचयस्तव शुक्रा व्राजन्तयीरते तव ज्योतिगुष्यच्छयः त्वमग्ने रुद्रो असुरो महो दिवः त्वगुं सद्दो मारुतं पृक्ष ईशिषे त्वं वातैररुणैर्यासि सङ्गयः त्वं पूषा विदतपाशिनुत्मनां देवा देवेषु श्रयध्वं प्रथमा द्वितीयेषु श्रयध्वं द्वितीयास्तृतीयेषु श्रयध्वं तृतीयाश्चतुर्देषु श्रयध्वं चतुर्धा पञ्चमेषु श्रयध्वं पञ्चमा षष्ठेषु श्रयध्वं षष्ठा सप्तमेषु श्रयध्वं सप्तमा अष्टमेषु श्रयध्वं अष्टमा नवमेषु श्रयध्वं नवमा दशमेषु श्रयध्वं दशमा एकादशेषु श्रयध्वं एकादशा द्वादशेषु श्रयध्वं द्वादशा त्रयोदशेषु श्रयध्वं त्रयोदशा चतुर्दशेषु श्रयध्वं चतुर्दशा पञ्चदशेषु श्रयध्वं पञ्चदशा षोडशेषु श्रयध्वं षोडशा सप्तदशेषु श्रयध्वं सप्तदशा अष्टादशेषु श्रयध्वं अष्टादशा एकान्नविगुंसेषु श्रयध्वं एकान्नविगुंसा विगुंसेषु श्रयध्वं विगुंसा एकविगुंसेषु श्रयध्वं एकविगुंसा द्वाविगुंसेषु श्रयध्वं द्वाविगुंसास्त्रयो विगुंसेषु श्रयध्वं त्रयोविगुंसा चतुर्विगुंसेषु श्रयध्वं चतुर्विगुंसा पञ्चविगुंसेषु श्रयध्वं पञ्चविगुंसा षड्विगुंसेषु श्रयध्वं षड्विगुंसा सप्तविगुंसेषु श्रयध्वं सप्तविगुंसा अष्टाविगुंसेषु श्रयध्वं अष्टाविगुंसा एकान्नत्रिगुंसेषु श्रयध्वं एकान्नत्रिगुंसास्त्रिगुंसेषु श्रयध्वं त्रिगुंसा एकत्रिगुंसेषु श्रयध्वं एकत्रिगुंसा द्वात्रिगुंसेषु श्रयध्वं द्वात्रिगुंसा त्रयस्त्रिगुंसेषु श्रयध्वं
देवास्त्रिरेकादशास्त्रिस्त्रयस्त्रिगुंसाः उत्तरे भवताम् उत्तरवत्मानवुत्तरसत्त्वानः यत्कामयिदं जुहोमि तन्मे समृध्यताम् वयुग्गस्यामपतयोरयीनाम् ॐ भूर्भुवस्वः स्वाहा ॐ नमो भगवते रुद्राय त्वमग्ने शतरुद्रीयम् इति अस्त्राय पटु ॐ भूर्भुवः सुवरोमिति दिग्बन्धः अगुंसः सुशिषद्वसुरन्तरिक्षसद्दोता भेदि सततिधिर्धुरो न सतु नुसद्वरसदुतसब्जोमसदब्जा गोजारुतजा अद्रिजारुतं बृहतु प्रतद्विष्णुस्तवते वीर्यायां मृगो न भीमः कुचरो गिरिष्ठाः यस्योरुषस्त्रिषु विक्रमणेषु अधिक्षयन्ति भुवनानि विश्वाम् त्र्यम्बकयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतातु तत्सवितुर्वृणीमहे वयं देवस्य भोजनं श्रेष्ठगुं सर्वधातमं तुरम्भगस्य धीमहि विष्णुर्योनिं कल्पयतु त्वष्टा रूपाणि विगुंसतु आशिञ्चतु प्रजापतिः धाता गद्बन्धधातु ते ॐ हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेक आसीत् सदाधार पृथिवीं द्यामुते मां कस्मै देवाय हविषा विधेमां पुरसा नमः ॐ ह्यः प्राणतो निमिषतो महित्वैकयद्राजा जगतो बभूव यईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेमां शिरसा नमः ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विसीमतः सुरुसो वेन आवह सबुध्निया उपमा अस्य विष्टा सतश्च योनिमसतश्च विवह दृष्ट्या नमः ॐ महीद्यौ पृथिवी च न यमै यज्ञं मिमिक्षतां पिपृता नो भरीमभिः मनसा नमः ॐ उपस्वासय पृथिवीमुतध्यां पुरुत्रा ते मनुतां विष्टितं जगतो सदुन्दुभे सजोरिन्द्रेण देवैर्दोराद्दवीयो अपसेदशत्रूणो वचसा नमः ॐ अग्ने नयसुपदाराये अस्मान् विश्वानि देववयुनानि विद्वान् युयोद्युस्मज्जुहुराणमेनो भूयिष्ठां ते नमभुक्तिं विधेमां पद्भ्या नमः ॐ याते अग्ने रुद्रयातनोस्तया नः पाहि तस्या आस्ते स्वाहा याते अग्नेयासया रजासया हरासया तनोर्वर्षिष्ठा गह्वरेष्ठोऽग्रं वचो अपावधीं त्वेषं वचो अपावधीगुं स्वाहा कराभ्या नमः ॐ यमै यमप्रस्तरमाहि सीदाङ्गिरोभिः पितृभिः संविधानः आत्वा मन्त्रा आकविशस्तावहन्त्वेनाराजन् हविषा मादयस्व करणाभ्या नमः वरसा शिरसा दृष्ट्या मनसा वचसा तथा पद्भ्यां कराभ्यां करणाभ्यां प्रणामोऽष्टाङ्ग उच्यते।